अत्यंत आनुकूल्यता फल सिद्धिरस्तु। विष्णुं जजवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वरदवक्त्राद्याः पारिषद्याः परश्शदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रजे। पवित्रो वा सर्वावस्थाङ्गतो विवा स्मरेत् पुण्डरीकाक्षं दबाह्याभ्यन्तरश्रुतिः। पुण्डरीकाक्षाय नमः। शाल्या आचम्या ओम अच्युताय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। ओम अच्युताय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। नारायणाय नमः। ओम माधवाय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः। ओम वामनाय नमः। ओम ऋषिकेशाय नमः। ओम पद्मनाभाय नमः। ओम दामोदराय नमः। यस्वजातवेदो भग्धन्निरृतं मम पशोकश्चमह्यमावः दिशो दशाः। ओं ज्योतिष्मतीन्द्वासादजामि ज्योतिष्कृतन्द्वासादजामि ज्योतिर्विदन्द्वासादजामि भास्वतीन्द्वासादजामि दीन्द्वासादजामि दीप्यमानान्द्वासादजामि रोचमानान्द्वासादजामि जस्रान्द्वासादजामि बृहज्ज्योतिषन्द्वासादजामि बोधजन्तीन्द्वासादजामि उद्दीप्यस्वजातभेदो भग्धन्निरृतं मम अशोकश्च मह्यमावह जीवनं च दिशो दशा। शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे जगाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्योत्तरदिक्प्रदेशे कृष्णागोदावरीयोर्मध्यदेशे शोभनस्थले लक्ष्मीनिवासस्थले नमस्तरे वद भगवद्भागवदाचार्यसन्निधौ अस्मिन्वर्तमानव्यवहारिकः प्रवारिषट्टिसंवत्सराणां मध्ये स्वस्ति श्रीक्रोधिनामसंवत्सरे दक्षिणाजने शरदृतौ आश्वयुजमासे अद्य चतुर्दश्यां शुभतिथौ वासरः वासरस्तु। शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्णये एवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य पुत्रोद्भवस्य ओम हिरण्यगर्भस्समवर्तदाग्रे भूतस्य धारपदरेक आसीत् सदा धार पृथिवीन्द्यामुदे महाङ्गस्मै देवाय हविषा विधेमा करिष्ये धनञ्ज करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्च्याः
विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितः ब्रह्मा मध्ये मातृगणाः स्मृताः पराः सर्वे सप्तद्वीपा वसुन्धराः अग्निस्थिताः सर्वे कलशाम्बुसमाश्रिताः कलशे सुधावरि पवित्रे उक्तैर्यज्ञेषु वर्धते इदगुं सर्वं विश्वभूतान्यापः प्राणावापः परवापो नमापोऽमृतमापः सम्राडापो विराडापः स्वराडापः उष्यापो ज्योतिगुष्यापो यजोष्यापः सत्यमापः सर्व आपो भूर्भुवः सुवराप ॐ गोदावरि सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु हस्ताङ्गदोऽपि वाचस्परे तुण्डरीकाक्षं दबाह्याभ्यन्तरश्रुतिः आराधनं करिष्ये ॐ नान्द्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं युद्धराजं ब्रह्मणां ब्रह्मणस्परान् शृण्वन्नोतुभिः सेदसादनम् नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये अधिपतिं नामि आवाहयामि आसनं समर्पयामि स्वामिन् सर्वजगन्नाथ यावत् पूजावसानगन्धावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु हो अर्घ्यं समर्पयामि पादयोः पाद्यं मुखे आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि मजाभुवस्थानपूर्जे महेरणाय चक्षसे शोभशिवनमोरजस्तस्य भार्यगते हनः स्नानानन्तरं शुद्धाचमनीयं समर्पयामि वस्त्रोपवीतार्थे अक्षदान् समर्पयामि आयुष्यमर्घ्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं हरिद्रारिचूर्णं समर्पयामि कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि पुष्पैश्च पूजयामि ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णिकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः श्रीमन्महागणाधिपतये नमः ॐ कुमारगुरवे नमः ॐ मक्षाभ्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ध्रुमते नमः सपरिवाराय महागणाधिपतये परिमलपत्रपुष्पाणि समर्पयामि ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निम् प्रत्यक्षदीपं दर्शयामि ॐ उद्दीप्य स्वजातभेदो भग्नन्निरृतिं मम मह्यमावह जीवनं च धूपदीपानन्ते शुद्धाचमनीयं समर्पयामि यथा भागशः फलनैवेद्यं विष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युन्नमाम्यहं विद्महे तीक्ष्णदग्गष्ट्राय धीमहि नारसिंहः प्रचोदयात् नारसिंह परब्रह्मणे नमः ययामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविभबन्धनान् मृत्योर्मुक्षीयमामृतात् यप्रचेतसे मेढृट्टमायदव्यसे वोचे मशन्तमगुं हृदे समर्पयामि ॐ विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ महासनं समर्पयामि मातर्नं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतजमस्तदेववनितां लोकैक श्रीमन्मन्दगडाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे यनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्
समर्पयामि वेंकटेशं ननाथो ननाथः सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ स्थानं ब्रह्माण्डे नास्ति किञ्चन वेंकटेश समो देवो न भूतो न भविष्यति ऋततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरजोधमुख्यं श्रीरामदूतं शिरसा नमामि रामी ब्रह्मणा वन्दमानस्तदाशास्ते गतमानो हविर्भिः अहेणमानो वरुणे हवोद्धरजगं समानः जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावना नमस्ते स्तुहृकेश महापुरुष पूर्वज वरुणान्तर्यामिनं भगवन्तं पुण्डरीकाक्षं ध्यायामि आवाहयामि नवरत्नखचित हेमसिंहासनं समर्पयामि आवाहितमण्डप नमः अनं समर्पयामि शीर्षा पुरुषः स भूमिं विश्वतो भृत्वा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं मृदत्वस्य यदन्नेनातिरोहति अतो ज्यायागश्च पूरुषः त्रिपादस्यामृतं दिवि पादोऽस्येह भवात् पुनः शासनानशने अभि विराजो अधिपूरुषः पश्चाद्भूमिमथो पुरः देवायज्ञमतन्वतः ग्रीष्मयुध्मशरद्धविः त्रिसप्तसमिधः कृताः देव्यग्नन्दन्वानाः पुरुषं तैयज्ञं बर्हिः प्रोक्षन् तेन देवा अयजन्त तस्माद्यज्ञात् सर्वहुतः पशोगस्तागश्चक्रे वायव्यान् तस्माद्यज्ञात् सर्वहुतः छन्दागुंसिजग्निरे तस्मात् यत्पुरुषं यदधुः मुखङ्गमस्य कौ बाहु ब्राह्मणोऽस्य मुखमासीत् ऊरु तदस्य यद्वैश्यः चन्द्रमा मनसो जातः मुखादिन्द्रश्च अग्निश्च नाभ्य आसीदन्तरिक्षम् पद्भ्यां भौमर्दिशश्रोत्रात् वेदाहमेतं पुरुषं महान्तम् सर्वाणि रूपाणि विचित्य धीरः धाता पुरस्ताद्यमुदा जहार प्रदिशश्च तस्रः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ पद्मालजायै नमः पद्मायै नमः सुजये नमः स्वाहायै नमः स्वधायै नमः सुधायै नमः धन्याय नमः हिरण्मये नमः लक्ष्मी नमः नित्यपुष्टाय नमः प्रिये नमः मदित्ये नमः दित्ये नमः दीप्ताय नमः वसुधाय नमः वसुधारिण्ये नमः कमलानुगान्ताय नमः क्षमान् क्षीरोरसम्भवान् विग्रहान् कृपराय नमः वृद्धये नमः मनखाय नमः हरिवल्लभाय नमः अशोकाय नमः मृदाय नमः दीप्ताय नमः लोकशोकविनाशिन्ये नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः पद्मसुन्दरे नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्ये नमः पद्मिन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः केनं प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रजहोदर्ये नमः चतुर्भुजाय नमः चन्द्रडोपाय नमः इन्दिराय नमः दिशीतराय नमः आख्लासरण्ये नमः पुट्ये नमः जवाय नमः जवकर्ये नमः दत्ये नमः विमलाय नमः विश्वशरण्ये नमः दुष्टे नमः दारिद्र्यनाशिन्ये नमः प्रेतपुत्करण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः बिल्वलये नमः वरारोहाय नमः तत्त्वन्ये नमः सुन्दराय उदाराङ्गाय नमः वरण्ये नमः हेममालिन्ये नमः धनधान्यगर्ये नमः सिद्धये नमः त्रेणसौम्याय नमः शुभप्रदाय नमः नृपवेत्मकदानन्दाय नमः वरलक्ष्मे नमः शुभाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मङ्गलदेव्यै नमः विष्णुवक्षस्थलस्थिताय नमः विष्णुपत्न्यै नमः प्रसन्नाक्ष्यै नमः नारायणसमाश्रिताय नमः दारिद्र्यध्वंसिन्यै नमः देव्यै नमः
वारिण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्म विष्णु शिवात्मिकाय नमः त्रिकालज्ञान संपन्न भुवनेश्वर्यै नमः जलिं समर्पयामि अत्र मण्डपस्थित देवताभ्यो नमः धूपमाघ्रापयामि ॐ मूर्धानन्दिवो अर्जं पृथिव्यावेश्वानरमृताय जातमग्निं कविगुं सम्राजमदसिञ्जनानामासन्नापात्रं जनयन्त देवाः तवेदो भग्धन्नरतिम्मवा पशोकश्च मह्यमावः सदिशो दश धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि यथा भागशः फलनैवेद्यं समर्पयामि प्रार्थद प्रजमेधासो अर्चता अर्चन्तु पुत्रका उत पुरन्नधृष्टमर्चता ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः पदिप्रसूतास्तानो मुञ्चन्द्वगुंहसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं मे स्या अतः शान्तिं प्रयच्छ मे नाम हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो तामवेदो लक्ष्मीमनपगामिनीं स्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं देवीमुपह्वजे श्रीर्मदेवी दुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं दृप्तां पद्मे स्थितां पद्मवर्णान्तामिहोपह्वजे श्रिजं चन्द्रां प्रभासां यशसा ज्वलन्तीं सृजन् लोके तामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः अस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमहं देवसखः कीर्तिश्च मनिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षत्पिपासामलां ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्करीषिणीं ईश्वरीं सर्वभूतानां तामिह श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो रजः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीस्रजतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातभेदो ममावः आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो ममावः तां महावः जातभेदो लक्ष्मीमनपगां यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले पद्मं मयि सन्निधत्स्व श्रियै जातश्रिय आनिर्याय श्रियं वयोजनितृभ्यो ददातु श्रियं वसाना अमृतत्व मायन् भजन्ति सद्यः समिधामि तद्यो न
प्रियमेधासो अर्चता अर्चन्दुपुत्रका उदपुरन्न धृष्ट्वर्चता अर्चद प्रार्चता आशुवसनान्यर्षाभिरेनो सुदुघाः पूजमानाः अभिचन्द्रावर्तमेनो हिरण्याभ्यश्वाहात् प्रथिनो देवसोमः पुण्डरीकाक्षाय नमः क्षाल्यः सुताय नमः ओम अनंताय नमः ओम गोविंदाय नमः वृक्षाल्यः ओम केशवाय नमः नारायणाय नमः दामोदराय नमः पृष्ठजिः कूर्मो देवता सुतलं छन्दः जने विनियोगः आनन्दाधनाय नमः प्रणवस्य परब्रह्मर्जिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे योगः ओगुं सुवहां महाञ्जनः यो देवस्सविदास्माकं धियो धर्मादिगोचराः प्रेरयेतस्य यद्भर्गस्तत्वरेण्यमुपास्महे शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्योत्तरदिक्प्रदेशे कृष्णा गोदावरीयोर्मध्यदेशे यजमानस्य लक्ष्मीनिवासस्थले समस्तदेवता भगवद्भागवताचार्यसन्निधौ उत्पन्नवर्तमान व्यवहारिकजान्त्रमाणेन प्रभवादि षष्ठसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे दक्षिणाजने शरदृतौ आश्वयुजमासे शुक्लपक्षे अद्याः चतुर्दश्यां चतुर्थौ सोमवासरे शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं घनविषयजनवजिष्ठायाम् अस्यां शुभतिथौ लक्ष्मी वीर्यविजया भजाजुरारोग्यैश्वर्याभिवृद्ध्यर्थम् करिष्ये समवर्तदाग्रे भूतस्य दारपदरेक आसीत् सदा धारपृथिवीन्द्यामुदय माङ्गस्मै देवाय हविषा विधेमा गणपतिगुं हवामहे कविं कवीनामोमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतभिस्सीधसादनम् महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युन्नमाम्यहम् तीक्ष्णदग्गुष्ट्राच धीमहि तन्नो नारसिंहः प्रचोदयात् मेढट्टमाय दव्यसे वोचे मचन्तमगुं हृदे क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतनमस्तदेववनितां लोकैकदीपाङ्कुरः ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् य विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनचतुर्भुजं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरजोधमुख्यं श्रीरामदूतं नमामि। ओं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय तगाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युं सर्वेश्वराय सदाशिवाय श्रीमन्महादेव नमः समर्पयामि। देवताभ्यो नमः। ओं फलनीर्या फला पुष्पायाश्च पुष्पिनीः तास्तानो मुञ्चन्द्वगुं हसः फलं मनोरथ हरिणीं सुवर्णरजतस्रजां हिरण्मयीं लक्ष्मीं जातभेदो ममावह आवह जातभेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहम् अश्वपूर्वमृधमध्यां हस्तिनाथ प्रबोधिनी श्रियं देवीमुपह्वजे श्रीर्मा देवी कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां दर्पयन्तीं तामिहोपह्वजे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं सृजन् लोके तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां द्वां वृणे द्वितीयवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः
अस्तु महान् देवसखः कीर्तिष्टमनिना सह भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे वासामलान् ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् पिमसमृद्धिं च सर्वान् निर्नदमे गृहात् समर्पयामि या फलनीर्या फला पुष्पायाश्च पुष्पिनीः बृहत्परिप्रसूतास्तानो सविदः प्रजवेश्विनः बाहुभ्यां पूष्णो हस्ताभ्यामाददे समर्पयामि पाणो बाणव्यानो दानः समानाः मध्ये मध्ये पानीयमुत्तरा भोजनहस्तप्रक्षालनम् ताम्बूलं नाय स्वाहा उदानाय स्वाहा नमानाय स्वाहा मध्ये पानीयं उत्तरा भोजनं समर्पयामि हस्तौ प्रक्षालयामि पादौ ताम्बूलं समर्पयामि मङ्गलनीराजनदीपम् वेदो भग्नन्नरदं मम पशोगश्च मह्यमावह जीवनं च दिशो दशः ॐ धरणिर्विश्वदर्शदो ज्योतिष्कृतस्य सूर्यः विश्वमाभासिरोचनम् मदीन्द्वासादयामि ज्योतिष्कृतन्द्वासादयामि ज्योतिर्विदन्द्वासादयामि भास्वतीन्द्वासादयामि ज्वलन्तीन्द्वासादयामि मल्मला भवन्तीन्द्वासादयामि दीप्यमानान्द्वासादयामि रोचमानान्द्वासादयामि यजस्रान्द्वासादयामि बृहज्योतिषन्द्वासादयामि बोधयन्तीन्द्वासादयामि दीपं दर्शयामि ॐ त्रम्मधः पूर्णं दधाति मधव्योसानीति एकधा ब्रह्मण उपहरति एकथैव यजमान दधाति शुद्धाचमनीयं समर्पयामि परमं परगुं सदा पश्यन्त सूरजः दिवीव चक्षुधा तदं तद्विप्र स्वविपन्यभो जागृवां दस्समिन्धते विष्णोर्यत्पारमं परम् आत्या अनन्तराजाय सर्वस्तोमोदिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै वतेनः आप्नोति सर्वं जगति विद्महे वासुदेवाय धीमहि प्रचोदयात् प्रियमेधासो अर्चदा अर्चन्तवत् उदपुरन्नधृट्वर्चदा अर्चद प्रार्चदा अनुजन्मान्तरकृतानि जातानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सलान्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन समर्पयामि ध्यानावाहनादि षोडशोपचारपूजया आवाहिता मंडपस्थितदेवताभ्यो नमः सुप्रीता सुप्रसन्नाः वरदा भवन्तु बृहस्पति प्रसूतास्तानो मुञ्चन्द्वगुंहसः देवास्तानि धर्माणि प्रथमान्यासन्नदेहनागं महिमानः सजन्ते यत्र पूर्वे सन्ति देवाः क्षेमाय पुनरागमनाय च साध्याः सन्ति देवाः
ते राजा वरुणो ध्रुवं देवो बृहस्पतिः त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषाः देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः प्रसाद सिद्धिरस्तु लक्ष्मी नारसिंह संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु।
చెక్. హలో హలో మైక్ చెక్. Test one. హలో హలో. One check. హలో హలో. కొంచెం మీరందరూ క్లియర్ చేయరా, కొంచెం మీరంతా క్లియర్ చేయండి, కొంచెం మీరందరూ కొంచెం అటు పక్కకి వెళ్ళండి, కొంచెం అందరూ కొంచెం ముందు అటు వెళ్ళండి, కొంచెం కొంచెం క్లియర్ చేయండి అమ్మా, కొంచెం క్లియర్ చేయండి. గణపతి ఫోటో తీయమ్మా అక్కడ. తీద్దాం తీద్దాం. ఇగో ఇక్కడ మోషన్ పోస్టర్ ఉందిగా, మోషన్ పోస్టర్ తీసుకొని ఫోటో అక్కడ తీసుకుని అంతే అంతే చెప్పేసి వాళ్ళకి వీడియో అదే వెళ్ళిద్దిగా బయటికి. ఇంకొస్తాడు ఫోటోలకు కాదు, వీడియో మోషన్ పోస్టర్ లాంచ్ ఉంది, ఇది చూసాక అక్కడికి వెళ్దాం గ్రూప్ ఫోటోలకి. ప్రతి ఓపెనింగ్ వచ్చి కంపు ఖాళీ ఖాళీ ఇటు ఇటు రండి, ఇటు ఇటువైపు తీసుకురా, ఇటు తీసుకురా, కొంచెం ఖాళీ పక్క రండి, పక్క రండి, పక్క రండి. ఆగిపోండి అందరూ, ఆగిపోండి, ఎక్కడ అక్కడ ఆగిపోండి, ఆగిపోండి అక్కడ బాబీ ఆపేసి అందరిని ఆగిపోండి అందరూ. సీనన్న రైటర్ గారు ఎక్కున్నారు, మొత్తం ఆపేసి మొత్తం సీనన్న అందరూ వెనక్కి పంపించు, మీరు అందరూ వెనక్కి పండి, కొంచెం వెనక్కి పండి, ఒక్క నిమిషం సార్. సార్ మోషన్ పోస్ట్ ఉంది ఇక్కడే, ఇక్కడికే వస్తారు సార్. మీరు అంతా ఖాళీ చేయండి, అంతా వెనక్కి వచ్చేయండి, పక్క రండి. సీనన్న సీనన్న ఎక్కడ ఉన్నా, సీనన్న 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 మోషన్ పోస్ట్ బాబుతో లాంచ్ చేద్దామా? సార్ సార్ రండి, వస్తున్నారు వస్తున్నారు. మీరంతా ఆగిపోండి, ఎక్కడ వాళ్ళు అక్కడ. ఇదంతా క్లియర్ చేయాలా బాబీ, క్లియర్ చేయాలి బాబీ, బాబీ అందరిని క్లియర్ చేపి వెనక్కి పంపి పంపి మొత్తాన్ని పంపి కిందకి పంపి అందరిని ఒక పని. బాబు ఎక్కడ అన్నగారు లాంచ్ చేయించండి. అఖండ తాండవం టైటిల్ థీమ్ వీడియో లాంచ్ అండి. అఖండ తాండవం అఖండ 2 తాండవం. బ్రహ్మణి తేజు అవ్వమ్మ పైకి రండి. ఇలా నిలబడి అందరూ వెనక్కి బాబు. అఖండ 2 తాండవం. అఖండ 2 తాండవం టైటిల్ థీమ్ వీడియో లాంచ్ ప్రారంభం.
ప్లే చేయండి. One more. Okay. అక్కడ ఫొటోస్ అక్కడ సీరన్న గ్రూప్ ఫొటోస్ అక్కడ తీసుకుందాం. ఒక గ్రూప్ ఫోటో తీసుకుందాం. అక్కడ పోయింది సెటప్ అక్కడ చేసుకుందాం. సంచి సైడ్ కొంచెం వెళ్ళిపోతున్నాను. గ్రూప్ ఫోటో వీళ్ళు వెళ్ళిపోతున్నారన్న. అందరు కలిపి గ్రూప్ ఫోటో అక్కడికే ఒక గ్రూప్ ఫోటో తీసుకుందాం అందరం కలిసి. టైం అసలు ఎలాగ సీరన్న అందరూ వచ్చేయండి. గ్రూప్ ఫోటో
ఖంగుమంది శంఖం కడగమద్ది పంకం చావుకైన జగం ధం ధం ధర్మవేడి శబ్దం
నువ్వు బాగుండాలంటే సొసైటీ బాగుండాలి. He's a legend.